श्रीगणेशाय नमः। ऋषयवूचुः। जितं जितं ते जितयज्ञभावनात् त्रयीं तनुं स्वां परिधुन्वते नमः। यद्रोमगर्तेषु निनिल्युरध्वरा तस्मै नमः कारणसूकराय ते। रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम्। छन्दांसि यस्य त्वचि बहिर्रोमस्वाज्यं दृशि त्वङ्घ्रिषु चादुर्होत्रम्। सृक्तुण्डाश्रीत्सुव ईशनासयोरिडोदरे चमसा कर्णरन्ध्रे। प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम्। दीक्षानुजन्मोपसद शिरोधरं त्वं प्रायणीयोदयनीयदंष्ट्रः। जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतो सभ्यावसत्यं चितयोऽसवो हि ते। सोमस्तु रेत सवनान्यवस्थिति संस्था विभेतास्तव देवधातवः। सत्राणि सर्वाणि शरीर सन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः। नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने। वैराग्यभक्त्यात्मजयानुभवितज्ञानाय विद्यागुरवे नमो नमः। दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभूः स भूधरा। यथा वन्नानि सरतो दता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी। त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दता धृतेन ते। चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः। संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता। विधेम चासि।